ओ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः, तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन च अद्य पुनरेकवारमस्माभिः भाद्रपदमासे शुक्लपक्षे त्रयोदश्यां बुधवासरे एतदनुसारं सेप्टेम्बर् मासस्य 27तमे दिनाङ्के 23 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं वयमेतस्य सद्ग्रन्थस्य समाराधनां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः किम् आत्मतत्त्वम् इति निरूपयन्ति। ब्रह्माभिन्नत्वविज्ञानं भवमोक्षस्य कारणं येनाद्वितीयमानन्दं ब्रह्म सम्पद्यते बुधैः। बुधपुरुषैः ज्ञानिपुरुषैः तत्त्वजिज्ञासुभिः एतेषां शब्दानाम् अखण्डिततया चिन्तनं कर्तव्यम् इति अत्र निगदितं वर्तते। इतः परम् अत्र भगवत्पादाः वर्णयन्ति, बोधयन्ति कोऽयमात्मा। आत्मस्वरूपस्य इदं प्रकरणं बहु महत्त्वपूर्णम् अस्माकं ज्ञानाय लाभाय वर्तते। ब्रह्मभूतस्तु संसृत्यै विद्वान् नावर्तते पुनः विज्ञातव्यमतः सम्यक् ब्रह्मा भिन्नत्वमात्मनः। आदौ पदच्छेदः। अतः ब्रह्मभूतः तु संसृत्यै विद्वान् न आवर्तते पुनः विज्ञातव्यम् अतः सम्यक् ब्रह्म अभिन्नत्वम् आत्मनः। आत्मनः अभिन्नत्वं सम्यक् विज्ञातव्यम्। इदं वचनं बहु महत्त्वपूर्णं वर्तते। अर्थात् यद् ब्रह्मतत्त्वमस्ति तद् ब्रह्मतत्त्वं भिन्नमस्ति इति न विज्ञातव्यम्।
अर्थात अभिन्नत्वमस्ति एतस्यैव विचारः करणीयः। यथा जीवो ब्रह्मैव नापरः इति भगवत्पादैः उक्तम् तद्वद् ब्रह्मविद् ब्रह्मैव भवति, पश्चात् जीवसंज्ञा न भवति। त्वमेवाहं न संशयः एतादृशी संज्ञा भवति। बिन्दुः सिन्धौ विलीनं भवति। अतः ब्रह्मतत्त्वस्य चर्चायां यः जीवः अस्ति तेन ब्रह्मात्मैक्यस्य अनुभूतिः कर्तव्या अस्ति। भूतलम् आगत्य कश्चिद् अनुभवः आवश्यकः अस्ति चेत् अयम् अनुभवः आवश्यकः अस्ति। ब्रह्मभूतः यः जीवः ब्रह्मभूतः ब्रह्मतत्त्वं जानाति, ब्रह्मतत्त्वे विलीनः भवति। संसृत्यै इति अत्र शब्दः वर्तते। संसृत्यै, संसृतिः शब्दः अस्ति संसाराय। संसृतिः नाम संसारः, संसरति इति संसारः। अनवरततया अखण्डिततया यत्र सर्वेषां जीवानाम् आवागमनं जन्म मृत्युः नैरन्तर्येण चलति सः संसारः, सा संसृतिः। अत्र तस्य संसृतिः इकारान्त स्त्रीलिङ्ग शब्दस्य चतुर्थी एकवचनं प्रयुक्तम् इति कृत्वा संसृत्यै अर्थात् संसाराय। किं संसाराय? तर्हि यदि विद्वान् इच्छति अहं संसाराय नास्मि, संसारः मह्यं नास्ति, अपितु अहं ब्रह्मतत्त्वाय अस्मि, अहं संसाराय नास्मि, अहं ब्रह्मतत्त्वाय अस्मि, एतादृशः विचारः यस्य मनसि वर्तते सः विद्वान्। अत्र विद्वान् इति शब्दस्यापि लक्षणं प्रदत्तं, परिभाषा च प्रदत्ता। एवञ्च यदि एकवारम् इदं ज्ञातं चेत् किमपि ज्ञातुं नावशिष्यते। एकेन विज्ञातेन सर्वं विज्ञातं भवति। संसारस्य पूर्णबोधः कदापि न भवति, संसारस्य पूर्णं ज्ञानं कदापि न भवति, अपितु ब्रह्मणः यदा पूर्णं ज्ञानं भवति चेत् सम्पूर्णस्य संसारस्य सम्पूर्णस्य ब्रह्माण्डस्य ज्ञानं स्वतः भवति। एकेन विज्ञातेन सर्वं विज्ञातं भवति। सर्वेषामपि विषयाणां किञ्चित् किञ्चित् ज्ञानमस्ति, तस्माद्वरम् एकस्य विषयस्य पूर्णं ज्ञानमस्ति। पुनरेकवारम्, बहूनां ग्रन्थानां किञ्चित् किञ्चित् ज्ञानमस्ति, तस्मात् श्रेष्ठं वर्तते यद् एकस्य ग्रन्थस्य पूर्णं ज्ञानमस्ति। तद्वत् संसारे स्थितानां पदार्थानां, जनानां, व्यवहाराणां किञ्चित् किञ्चित् ज्ञानमस्ति, तस्माद्वरम् एकस्य ब्रह्मणः पूर्णं ज्ञानं स्यात्। अतः अत्र प्रोक्तं यत् विज्ञातव्यम् अतः सम्यक् ब्रह्मा भिन्नत्वमात्मनः। आत्मनः ब्रह्म अभिन्नम् अस्ति इति विज्ञातव्यम्। अयम् आत्मा एव ब्रह्म अस्ति, एतादृशं ज्ञानम्, एकं ज्ञानम् एव विज्ञातव्यम् अर्थात् ज्ञातुं योग्यम् अस्ति। अयम् आत्मा ब्रह्म इत्यस्य महावाक्यस्य अत्र दृढीकरणं वर्तते भिन्नैः शब्दैः। संसारे यावन्तः जीवाः सन्ति, प्रतिशरीरं यः आत्मा भिन्नः प्रतीयते तत् प्रतिशरीरं शरीरं नास्ति, अपितु नद्यः सन्ति। एताः सर्वाः नद्यः प्रवाहिताः सन्ति। एवं च एकं तु निश्चितमस्ति यत् सर्वासामपि नदीनां प्रवाहः समुद्राभिमुखः भवति। समुद्रं प्रति प्रवहन्त्यमाः नद्यः, प्रवहन्ति इमाः प्रवहन्त्यमाः नद्यः, सरितः, निम्नगाः, अपगाः
इमाः नद्यः प्रवहिताः प्रवाहिताः सन्ति। तर्हि यथा नदीनां प्रवाहः, यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति। श्रीमद्भगवद्गीतायाम् 11 अध्याये भगवता उक्तं वर्तते यद् नदीनां प्रवाहः समुद्रं प्रति गच्छति, यथा आकाशात् पतितं तोयं सागरं प्रति गच्छति, समुद्रं प्रति गच्छति, यथा गच्छति सागरं, तद्वत् सर्वेषामपि जीवानां प्रवाहः, सर्वेषामपि जीवात्मनां प्रवाहः परमात्मानं प्रति प्रवहति। तर्हि बहवः प्रवाहाः सन्ति, किन्तु तेषां सर्वेषामपि प्रवाहाणां प्रवाहः वर्तते समुद्रं प्रति। तद्वत् भूतले बहवः जीवाः सन्ति, किन्तु तेषां सर्वेषां जीवानां प्रवाहः वर्तते परमात्मानं प्रति, ब्रह्म प्रति। ब्रह्म शब्द नपुंसकलिङ्गे अस्ति इति कृत्वा द्वितीय एकवचनमपि ब्रह्म एव भवति। ब्रह्म ब्रह्मणि ब्रह्माणि, ब्रह्म ब्रह्मणि ब्रह्माणि, एवं प्रकारेण रूपाणि भवन्ति। तर्हि एतस्य ब्रह्मणः समाराधना एव एतस्य जीवस्य परमं चरमं लक्ष्यं वर्तते। अतः अत्र उक्तं ब्रह्मभूतः आत्मा। अत्र ब्रह्मभूतः इति पुल्लिङ्गे शब्दः प्रयुक्तः। ब्रह्मभूतः अर्थात् ब्रह्मत्वं प्राप्तः, प्राप्त ब्रह्मत्वं, येन ब्रह्मत्वं प्राप्तमस्ति, तादृशः आत्मा, तादृशः जीवः। अनेन जीवेन, अनेन आत्मना वा एकः एव अभ्यासः कर्तव्यः अस्ति, एका एव अनुभूतिः कर्तव्या अस्ति। यथा नद्यः समुद्रं मिलन्ति तद्वत् सर्वेपि जीवाः, सर्वेपि प्रतिशरीरं भिन्नतया पृथक्तया अवलोक्यमानाः आत्मानः परमात्मानम् एव मिलन्ति। एतस्यैव अत्र चिन्तनं कर्तव्यमस्ति। ज्ञातुं योग्यं, विज्ञातुं योग्यं यदि किमपि अस्ति चेत् इदमेकमेव वर्तते। विज्ञातव्यम् अतः सम्यक् ब्रह्मा भिन्नत्वमात्मनः। विद्वान् न आवर्तते, न आवर्तते नाम पुनः अत्र कदापि नागच्छति। अत्र कदापि नागच्छति नाम संसारं कदापि न प्राप्नोति। एतादृशं दृढं चिन्तनं यस्मिन् वर्तते सः महापुरुषः अस्ति, सः विद्वान् अस्ति। सः विद्वान्, सः महापुरुषः कदापि पुनः संसारं न प्राप्नोति। अर्थात् पुनरपि जननं पुनरपि मरणम्, इयं यात्रा यस्य पूर्णा भवति। कस्य यात्रा पूर्णा भवति? यः आत्मा ब्रह्मभूतः। एतस्य श्लोकस्य अयं ब्रह्मभूतः इति एकः शब्दः विशेषणं वर्तते आत्मनः। आत्मा ब्रह्मभूतः, ब्रह्मत्वं प्राप्तः इति ब्रह्मभूतः। तर्हि यः आत्मा ब्रह्मभूतः, यः आत्मा ऐक्यम् अनुभवति ब्रह्मणा सह, अहं ब्रह्मास्मि, अयम् आत्मा ब्रह्म, एतादृशी अनुभूति यस्य स्थिरा दृढा च जाता वर्तते सः संसारं पुनः कदापि नागच्छति, पुनः संस्कृतिं न आवर्तते, संसार प्राप्तिं न करोति, पुनः नागच्छति इति अत्र प्रोक्तं वर्तते। विज्ञातव्यमतः सम्यक् ब्रह्मा भिन्नत्वमात्मनः। यावत् भेदभावः अस्ति, यावत् भेददृष्टिः अस्ति, तावत् वारं वारं संसारे आगमनम् अस्ति। भेदभावः अस्ति, भेददृष्टिः अस्ति। तदा यावत् द्वैतभावः अस्ति तावत् कालपर्यन्तं भूतले आवागमनं भवति, भविष्यति च। किन्तु अभेददृष्टिः आगमिष्यति। मयि यः आत्मा अस्ति स एव आत्मा सर्वेषु वर्तते। एवं च सर्वेषामपि आत्मनाम् इदमेकं गौरवमस्ति, एते सर्वेपि ब्रह्मभूताः। एतादृशः भावः भवति चेत् सः विद्वान् अस्ति,
तादृशः विद्वान् पुनः संसारं न प्रविशति। परमात्मा कथयति तव प्रवेशः नास्ति तत्र संसारे। कदा? यदा अयं भावः दृढः भवति तदा। कः भावः दृढः कर्तव्यः अस्ति? अयमात्मा ब्रह्म। एतस्य श्लोकस्य यदि एकेन वाक्येन एकेन पदेन निरूपणं कर्तव्यमस्ति चेत् तत्पदं तद्वाक्यं वा वर्तते अयमात्मा ब्रह्म। किन्तु न केवलं वाचि, न केवलं वक्तुम्, अपितु अनुभवितुम्। यदा इदं वाक्यं सिद्धं भवति पश्चात् पुनः अत्र प्रवेशः नास्ति। संसरति इति संसारः। संसारस्य एतादृशी व्याख्या व्युत्पत्ति वा दत्ता वर्तते, कृता वर्तते। किन्तु अयं जीवभूतः आत्मा यदा ब्रह्मभूतः भवति चेत् पुनः कदापि अत्र नागच्छति। संसारस्य नियमः अस्ति परिवर्तनम्। परिवर्तनम् इति संसारस्य नियमः। तर्हि ब्रह्मभूतस्य आत्मनः एव अत्र परिवर्तनं नास्ति, अर्थात् प्रत्यागमनं नास्ति, पुनः नागच्छति इति अत्र प्रोक्तं वर्तते। अतः अपरोक्षानुभवः, ब्रह्मानुभवः, ब्रह्मानुभूतिः अनेन वाक्येन, अनेन श्लोकेन, अनेन सिद्धान्तेन वा अस्माभिः कर्तव्यः वर्तते, अनुभवः कर्तव्यः वर्तते। अयमात्मा ब्रह्म। अत्र अयं नाम कः? यः आत्मा मयि अस्ति सः आत्मा ब्रह्म। अयम् आत्मा ब्रह्म इति महावाक्यं वर्तते। कस्य वेदस्य महावाक्यमस्ति? अथर्ववेदस्य। चत्वारः वेदाः अस्माभिः क्रमेण स्मर्तव्याः, एवं च चतुर्णामपि वेदानां तत्तद् महावाक्यमपि अस्माभिः स्थिरं कर्तव्यम्। ऋग्वेदस्य महावाक्यमस्ति प्रज्ञानं ब्रह्म। यजुर्वेदस्य महावाक्यमस्ति अहं ब्रह्मास्मि। सामवेदस्य महावाक्यमस्ति तत्त्वमसि। एवं च अथर्ववेदस्य महावाक्यं वर्तते अयमात्मा ब्रह्म। तर्हि एतस्य विषयस्य अन्ततो गत्वा चतुर्णामपि वाक्यानाम् एकमेव तत्त्वमस्ति। तथापि अत्र विविधैः पृथक् शब्दैः विषयः प्रतिपादितः वर्तते इति उपनिषदः वदन्ति, शास्त्राणि कथयन्ति, महापुरुषाः निगदन्ति। तर्हि अत्र उक्तं ब्रह्मभूतस्तु संसृत्यै विद्वान् नावर्तते पुनः। यः अत्र पुनः संसारम् आगन्तुं नेच्छति सः विद्वान्। एतादृशः अपि एकः अर्थः अत्र घटितुं शक्यते। यः संसारं पुनः आगन्तुं नेच्छति सः विद्वान्, सः ब्रह्मभूतः। अतः एतस्य एकस्य तत्त्वस्य एव ज्ञानम् अनिवार्यं वर्तते। अन्यत् सर्वं यदि वयं न जानीमः चेत् तत्र न हानिः, किन्तु एतस्य अनुभवः न भवति, एतस्य वाक्यस्य अनुभवः न भवति, एतस्य सिद्धान्तस्य अनुभवः न भवति चेत् अस्माकं महती हानिः, महती हानिः। अतः अत्र उक्तं वर्तते यत् यथा नदीनां प्रवाहः समुद्राभिमुखः भवति तद्वद् अस्माकमपि प्रवाहः यदि ब्रह्माभिमुखः भवति चेत् पुनः अत्र आगमनं नास्ति। इदम् एकमेव तत्त्वं ज्ञेयमस्ति। सा च अनुभूतिः अस्माभिः कर्तव्या वर्तते। अयम् एकः सिद्धान्तः अत्र दर्शितः। ब्रह्मभूतस्तु संसृत्यै विद्वान् नावर्तते पुनः विज्ञातव्यमथ सम्यक् ब्रह्माभिन्नत्वमात्मनः। अत्र सम्यक् इति शब्दः प्रयुक्तः। सम्यक् इति अव्ययपदमस्ति। सम्यक् प्रकारेण, केवलं वक्तुम् एव न, अपितु अनुभवितुम्। अतः सम्यक् इति शब्दः प्रयुक्तः। विज्ञातव्यमतः सम्यक्, सम्यक् प्रकारेण ब्रह्मतत्त्वं ज्ञेयम्। उपरिष्टात् उपरिष्टात् एव न, केवलं वाचि एव न, अपितु व्यवहारे इदं तत्त्वम् अस्माभिः ज्ञेयमस्ति। तदपि तत्त्वम् अस्माभिः सम्यक् प्रकारेण ज्ञेयमस्ति। तदानीं पुनः न आवर्तते, अत्र पुनः आगमनं न भवति। अतः अस्माभिः विचार्यते अत्र अव्ययशब्दः कदाचित् श्लोकानां शब्दपूर्त्यै कृतः स्यात्,
किन्तु सर्वत्र अव्ययानाम् उपयोगः पादपूर्त्यै न भवति, तत्र विशिष्टाः अर्थाः निहिताः भवन्ति। तदत्र प्रोक्तं विज्ञातव्यमतः सम्यक्, सम्यक् प्रकारेण अस्माभिः एतत् तत्त्वं विज्ञातव्यं, सम्यक् प्रकारेण अस्माभिः इयम् अनुभूतिः कर्तव्या इति प्रोक्तं वर्तते। ततः अग्रे अग्रिमः यः श्लोकः अस्ति तस्य अनुसन्धानं कुर्मः। सत्यं ज्ञानमनन्तं ब्रह्म विशुद्धं परं स्वतः सिद्धं नित्यानन्दैकरसं प्रत्यगभिन्नं निरन्तरं जयति। आर्यावृत्तमस्ति। यस्यापादे प्रथमे 12 मात्रास्तथा तृतीयेऽपि 18 द्वितीये चतुर्थके 15 सार्या। एवं प्रकारेण आर्यावृत्तस्य लक्षणं छन्दशास्त्रे प्रदत्तं वर्तते। सत्यं ज्ञानमनन्तं ब्रह्म विशुद्धं परं स्वतः सिद्धम्। एतत् सर्वं स्वतः सिद्धमस्ति। सिद्धं कर्तुम् अस्माभिः प्रयासः कर्तव्यः नास्ति। यद् ब्रह्म तत्त्वं सत्यमस्ति वा नास्ति इत्यस्य निर्णयः प्रथमः कर्तव्यः, तदनन्तरम् अनुभूतिः। ऋषयः कथयन्ति न, अस्माभिः सा अनुभूतिः कृता, निर्णयः कृतः, सिद्धान्तः प्रदत्तः, इदानीं त्वया साक्षात् अनुभूतिः एव कर्तव्या वर्तते। तत्र परीक्षणस्य आवश्यकता नास्ति। अतः आदौ पदच्छेदः। सत्यं ज्ञानम् अनन्तं ब्रह्म विशुद्धं परं स्वतः सिद्धं नित्यानन्दैकरसं प्रत्यक् अभिन्नं निरन्तरं जयति। बहु सरलः अयं श्लोकः अस्ति, किन्तु अत्र प्रयुक्ताः शब्दाः बहु महत्त्वपूर्णाः सन्ति। सर्वाण्यपि विशेषणानि सन्ति भवतु ब्रह्मणः। यस्य तत्त्वस्य अस्माभिः उपासना कर्तव्या अस्ति तत् तत्त्वं कीदृशमस्ति, कीदृशैः विशेषणैः विभूषितमस्ति, तदत्र निरूपितमस्ति। तर्हि तत्र प्रथमः शब्दः अस्ति सत्यम्। ब्रह्मशब्द नपुंसकलिङ्गे वर्तते इति कृत्वा एतानि सर्वाण्यपि विशेषणानि नपुंसकलिङ्गे एव प्रयुक्तानि सन्ति। कारणं यल्लिङ्गं यद्वचनं या च विभक्तिर्विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिर्विशेषणस्यापि। तर्हि एवं प्रकारेण अत्र अस्माकं यद् विशेष्यमस्ति तद् विशेष्यमस्ति ब्रह्म। ब्रह्म शब्द नपुंसकलिङ्गे अस्ति इति कृत्वा ब्रह्मणः सर्वाण्यपि विशेषणानि अपि नपुंसकलिङ्गे एव सन्ति। ब्रह्म शब्द अस्माकं केन्द्रस्थाने वर्तते। तदनन्तरं प्रतिशब्दानाम् अत्र उपयोगः कर्तव्यः। कीदृशं ब्रह्म तत्त्वं वा कीदृशं ब्रह्म। तर्हि प्रथमः शब्दः अस्ति सत्यम्। ब्रह्म सत्यम्, सत्यं ब्रह्म एतद् वक्तुं शक्यते। ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति उक्तमस्ति। श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिभिः ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः तत्र अस्ति। तर्हि ब्रह्म कीदृशं तत्त्वं सत्यं। तर्हि प्रश्नः भवति सत्यं नाम किम्? सत्यशब्दस्य कोऽर्थः? सत्यं नाम किम्? तर्हि त्रिकालाबाधितं यत् तत् सत्यम्। कालस्य देशस्य कालस्य प्रभावः यस्मिन् न पतति तत् सत्यम्। देशस्यापि प्रभावः नास्ति। यस्मिन् कस्मिन्नपि देशे सत्यं सत्यं भवति। सूर्यः प्रकाशितः अस्ति, अर्थात् सूर्यः जगते प्रकाशं ददाति, अर्थात् सूर्यः जगत् प्रकाशयति। इदं सत्यमस्ति। यस्मिन् कस्मिन्नपि देशे गच्छतु, यस्मिन् कस्मिन्नपि युगे भवन्तु भवन्तः, सत्युगे अपि इदं वाक्यं सत्यमासीत्, त्रेतायुगे अपि इदं वाक्यं सत्यमासीत्, द्वापरेऽपि कलौ अपि। सूर्यः जगत् प्रकाशयति इदं वचनम् इदं वाक्यं सत्यमस्ति, त्रिकालाबाधितमस्ति। अत्र कालस्य प्रभावः नास्ति। भूतकाले यत् सत्यमासीत् तद् वर्तमाने नास्ति, वर्तमाने यत् सत्यमस्ति तद् भविष्यत्काले नास्ति चेत् एतत् सत्यं सत्यं नास्ति, अयं व्यवहारः अस्ति। व्यवहारे एतादृशं भवति। भूतकाले कृतः व्यवहारः
कदाचित् सः व्यवहारः सत्यः आसीत्, किन्तु वर्तमान काले कृतः स एव व्यवहारः सत्यः नास्ति। तर्हि व्यवहारे कालप्रभावः अस्ति, किन्तु सत्ये कालप्रभावः नास्ति। सत्यं कालेन प्रभावितं नास्ति, त्रिकालाबाधितं सत्यं। त्रिषु कालेषु यस्य स्थितिः समाना एव भवति, यस्य महत्त्वं समानमेव भवति, तादृशमिदं ब्रह्मतत्त्वमस्ति इति कृत्वा ब्रह्मतत्त्वस्य इदमेकं विशेषणम् अत्र प्रयुक्तं, यद् ब्रह्म सत्यं त्रिकालाबाधितमस्ति। ऋषिभिः मुनिभिः इयम् अनुभूतिः यस्मिन् युगे यस्मिन् समये कृता सैव अनुभूतिः इदानीमपि सत्या वर्तते, तथैवास्ति इति कृत्वा सत्यशब्दस्य प्रयोगः ऋषिभिः यदा कृतः तदानीमपि उचितः प्रयोगः, इदानीं यदि वयं कुर्मः चेदपि उचितः प्रयोगः, भविष्यत्कालेपि अयं प्रयोगः उचितः एव। अयमात्मा ब्रह्म इदं वचनं सत्युगे यथा यथोक्तमासीत् तद्वत् इदानीमपि यथोक्तं वर्तते, भविष्यत्कालेपि इदं वचनं सत्यमेव भविष्यति। यावन्ति युगानि गच्छन्ति एतानि वाक्यानि महावाक्यानि एव भविष्यन्ति, एतानि वाक्यानि महावाक्यानि एव सन्ति। प्रज्ञानं ब्रह्म, अहं ब्रह्मास्मि, तत्त्वमसि, अयमात्मा ब्रह्म, चत्वारि महावाक्यानि सन्ति। अर्थात् सर्वेषु कालेषु इदं वचनं वचनमेव अस्ति। अतः अत्र एकं विशेषणं प्रदत्तं सत्यं। ब्रह्म ज्ञानं, द्वितीयः शब्दः अस्ति ज्ञानं, ब्रह्म ज्ञानं, ज्ञानम् एव ब्रह्म, ब्रह्म एव ज्ञानं वा ब्रह्मणः ज्ञानं, ब्रह्म तत्त्वस्य ज्ञानं। यदि किमपि ज्ञेयमस्ति, ज्ञातुं योग्यं ज्ञेयमस्ति चेत् तद् ज्ञेयम् इदं ब्रह्म तत्त्वम् एव वर्तते। एकस्य ब्रह्मणः ज्ञानं भवति चेत् निखिलमपि ज्ञानं जातम् इति अस्माभिः चिन्तनीयं, विचारणीयम्। अतः द्वितीयः शब्दः अत्र प्रयुक्तः वर्तते ज्ञानम्। ज्ञानशब्दः बहु महत्त्वपूर्णः अस्ति। पुनश्च उपनिषत्सु उक्तं वर्तते ज्ञानशब्दस्य अर्थः एव भवति ब्रह्मज्ञानम्। विद्याशब्दस्य अर्थः एव भवति आत्मविद्या। विद्या नाम किम्? तर्हि आत्मनः विद्या इति आत्मविद्या, ब्रह्मणः ज्ञानम् एव ब्रह्मज्ञानम्। ज्ञानशब्दस्य पुनः स्पष्टता कर्तव्या न भवति। ज्ञानशब्दस्य एकः एव अर्थः भवति, तस्य ज्ञानमस्ति। प्रज्ञानं ब्रह्म, अत्र ऋग्वेदस्य महावाक्यम् अस्माभिः स्मर्तव्यं भविष्यति। ऋग्वेदस्य महावाक्यं प्रज्ञानं ब्रह्म, प्रकृष्टतया विशिष्टतया यद् ज्ञानं शास्त्रेषु उपनिषत्सु वेदेषु निरूपितं प्रतिपादितम् अस्ति तद् प्रकृष्टं ज्ञानं विशिष्टं ज्ञानम् एव ब्रह्म, प्रज्ञानं ब्रह्म। तर्हि अत्र पुनः द्वितीय महावाक्यस्यापि अत्र बोधः भवति द्वितीयेन शब्देन। अतः प्रज्ञानं ब्रह्म, केन्द्रस्थाने अस्ति ब्रह्म शब्दः। प्रथमं विशेषणम् आसीत् ब्रह्मणः सत्यं, द्वितीयं विशेषणं वर्तते ज्ञानं, तृतीयं विशेषणमस्ति अत्र अनन्तं। ब्रह्म अनन्तं, ब्रह्मत्वनन्तं, यस्य अन्तः नास्ति। यस्य आदि नास्ति चेत् अन्तः कथं भवितुमर्हति इति कृत्वा अनन्तं, न अन्तः वा न अन्तः, यस्य अन्तं नास्ति, परिसमाप्तिः नास्ति, तस्य कस्य ब्रह्मणः अनन्तं, अनन्तं ब्रह्म इति अत्र प्रोक्तम्। पश्चात् अग्रिमं विशेषणं वर्तते विशुद्धं, ब्रह्म विशुद्धम्। अस्माभिः तत्तत्त्वं शुद्धं न कर्तव्यमस्ति, स्वतः तत्तत्त्वं शुद्धमस्ति इति कृत्वा विशुद्धं, विशिष्टतया विशेषतया यत् शुद्धमस्ति तत्त्वं तत्तत्त्वं ब्रह्मतत्त्वं विशुद्धम्। ब्रह्म सत्यं, ब्रह्म ज्ञानं, ब्रह्म अनन्तं, ब्रह्म विशुद्धम्। एतानि सर्वाण्यपि विशेषणानि सन्ति, तानि विशेषणानि अस्माभिः स्थिरीकर्तव्यानि सन्ति। अत्र स्थिरीकर्तव्यानि इति च्वी प्रयोगः, अस्थिरं स्थिरं करोति इति स्थिरीकरोति।
तर्हि एतत् तत्त्वम् एतत् ब्रह्मतत्त्वं कदाचित् अद्यावधि अस्मासु स्थिरं नास्ति, तद् अस्थिरं स्थिरं कर्तव्यमस्ति इति कृत्वा स्थिरीकरोति। इदं ब्रह्मतत्त्वं विशुद्धम् अस्ति, इदं ब्रह्मतत्त्वं परम् अस्ति, श्रेष्ठम् अस्ति। एतस्मादपरं किंचिन् मनःशुद्ध्यै न विद्यते। श्रीमद्भागवत महापुराणे माहात्म्ये यथा उक्तं वर्तते यत् श्रीमद्भागवत महापुराणम् एव मनः शुद्ध्यै अस्ति, तद्वत् परं विशुद्धं ब्रह्मतत्त्वम्, परं श्रेष्ठं। परं शब्दस्य अर्थः अस्ति सर्वोत्कृष्टं, यस्य उपरि किमपि नास्ति, स एव सर्वेषाम् उपरि इति कृत्वा अत्र उक्तं विशुद्धं परम्। पश्चादुक्तं स्वतः सिद्धम्। ब्रह्मतत्त्वं कदापि न कथयति यत् कश्चित् आगत्य निर्णयं करोति वा रूपसिद्धिं, यथा व्याकरणे रूपसिद्धिं भवति, शुद्ध्युपास्यमिति रूपं सिद्धं कर्तव्यं भवति, तद्वदत्र ब्रह्मतत्त्वं विशुद्धम् अस्ति इति सिद्धं कुर्वन्तु। तर्हि ऋषिभिः मुनिभिः ब्रह्मतत्त्वं सिद्धं कृतमिति न, एतत् तत्त्वं स्वतः सिद्धम् अस्ति। स्वतः सिद्धं, स्वयं सिद्धं, स्वयं सिद्धं। यथा वने सिंहः राजा अस्ति इति स्वतः सिद्धम् अस्ति, स्वतः सिद्धं। तत्र निर्वाचनं न भवति, तत् सिद्धं न कर्तव्यं भवति। यद् विगतेषु मासेषु सिंहः राजा आसीत्, इदानीम् अग्रिमेषु मासेषु अपि सिंहः एव राजा भविष्यति वा न इति अस्माभिः सिद्धं कर्तव्यं भविष्यति। न, अनादिकालादस्ति। नाभिषेको न संस्कारो सिंहस्य क्रियते मृगैः, विक्रमार्जितसत्त्वस्य स्वयमेव मृगेन्द्रता। तद्वत् स्वयमेव मृगेन्द्रता वर्तते तस्य ब्रह्मणः अपि। ब्रह्मणः सत्ता स्वयं सिद्धा, तेन सिद्धं कृतमस्ति। सिद्धं कृत्वा एव तेन तत्पदं तत्स्थानं प्राप्तं वर्तते। अस्माभिः तत् सिद्धं कर्तव्यं नास्ति। आदौ अहं सिद्धं करिष्यामि, निर्णयान्ते अहं विचारयिष्यामि यद् ब्रह्मतत्त्वस्य उपासना कर्तव्या वा न। स्वतः सिद्धं, स्वयं सिद्धं। केचन स्वयं सिद्धाः भवन्ति। स्वयं सिद्धाः नाम प्राक्तजन्मनः संस्काराः भवन्ति चेत् ते स्वयं सिद्धाः भवन्ति। स्वयं सिद्धाः नाम योगभ्रष्ट आत्मानः ये भवन्ति ते प्रायः स्वयं सिद्धाः भवन्ति। जानन्ति विगत जन्मनि अस्माकं यात्रा कियती आसीत्, ततः अग्रे इयं यात्रा वर्तते इति ते जानन्ति। स्वयं सिद्धं वर्तते। ते पाठनीयाः न भवन्ति, बोधनीयाः न भवन्ति, ते जानन्ति। अतः अत्र उक्तं स्वतः सिद्धं, स्वयं सिद्धम्। इदं ब्रह्मतत्त्वं स्वतः सिद्धम् अस्ति, स्वयमेव मृगेन्द्रता, तद्वदस्ति। नित्यानन्दैकरसं, नित्य आनंद एक रसे एव अयम् अस्ति ईश्वरः। इदम् अस्ति ब्रह्म, नित्य आनन्दे अस्ति। वयमपि आनन्दे भवामः, किन्तु नित्य आनन्दे न भवामः। कदाचित् कदाचित् आनन्दे भवामः। संसारे निवसामः, संसारस्य प्रभावः पतति चेत् कदाचित् अयम् आनन्दः लुप्तः भवति, कदाचित् गुप्तः भवति। यदि संसारस्य प्रभावः अस्मासु नास्ति चेत् नित्यानन्दः, नान्यथा लुप्तानन्दः, गुप्तानन्दः, किन्तु सहजानन्दः नास्ति। सहजतया सर्वासु अवस्थासु सर्वेषु कालेषु आनन्दः नास्ति। सः सदा सर्वदा नित्य आनन्दे अस्ति। गोकुले अस्ति चेदपि आनन्दः, मथुरायाम् अस्ति चेदपि आनन्दे, द्वारिकायाम् अस्ति चेदपि आनन्दः, अत्र प्रभासतीर्थे पुनः स्वधाम गमनं कर्तुम् आगच्छति चेदपि आनन्दः। इति कृत्वा सच्चिदानन्दरूपाय इति अस्माभिः उच्यते। सः नित्य आनन्दैकरसः। ब्रह्मतत्त्वं कीदृशमस्ति? नित्यानन्दैकरसम्, प्रत्यग् अभिन्नम्। सर्वेषु शरीरेषु इदं तत्त्वम् अभिन्नतया अस्ति। अत्र भेददृष्टिः नास्ति, भेदभावः नास्ति। एतस्मिन् महापुरुषे इदं ब्रह्मतत्त्वम् एवं प्रकारेण विलसति, अत्र इदं ब्रह्मतत्त्वम् एवं प्रकारेण विलसति। भवतु सः मूर्खः अस्ति वा विद्वान् अस्ति, महापुरुषः अस्ति वा सामान्यपुरुषः अस्ति, किन्तु तत्र ब्रह्मतत्त्वं तु समानरूपेणैव विलसति, अभिन्नतया विलसति। तत्र पक्षपातः नास्ति।
समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समः संग विवर्जितः। तर्हि अभेद दृष्ट्या सर्वत्र समान भावेन इदं तत्त्वं स्थिरं वर्तते, पुनश्च निरन्तरम् अस्ति। एतस्य एकः कालः भवति, प्रातः काले एव ब्रह्म तत्त्वं भवति, मध्याह्ने न भवति, कदाचित् मध्याह्ने भवति चेत् सायं तु नैव भवति, सायमपि कदाचित् सन्ध्या कारणेन कदाचित् भवति, रात्रौ न भवति। यदा जागरणमस्ति तदानीमेव ब्रह्म तत्त्वम् अस्ति, शयनमस्ति चेत् ब्रह्म तत्त्वं नास्ति, न निरन्तरं जयति इति अत्र प्रोक्तं वर्तते। नैरन्तर्येण इदं तत्त्वं वर्तते, इदं तत्त्वं विराजते नैरन्तर्येण, निरन्तरम् अखण्डिततया सत्युगात् आरभ्य कलियुगं यावत् इदं तत्त्वं निरन्तरं प्रवहति। निरन्तरम् एतस्य तत्त्वस्य जयघोषः अस्ति इति कृत्वा जयति इति एतस्य श्लोकस्य क्रियापदं वर्तते। क्रियापदमेव एतस्य व्याख्यानस्य अन्तिमं पदमस्ति। तर्हि एतेषां सर्वेषामपि शब्दानाम् अस्माभिः अनुसन्धानं कर्तव्यम्। अत्र एकं ब्रह्म इति विशेष्य पदम्, अन्यानि सर्वाण्यपि विशेषणपदानि सन्ति। एतस्य श्लोकस्य एकं क्रियापदमस्ति, तत् क्रियापदं वर्तते जयति। एतस्य ब्रह्मतत्त्वस्य जयः। अस्तु, कालः सञ्जातः इति कृत्वा द्वाभ्यां श्लोकाभ्याम् अयं जनः अपि धन्यवादपुरस्सरः अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।